श्री गुरुभ्यो नमः। हरि ओम। नेत्राजिन्याः केशवाय स्वाहा, नारायणाय स्वाहा, माधवाय स्वाहा, गोविंदाय नमः, विष्णवे नमः, मधुसूदनाय नमः, त्रिविक्रमाय नमः, वामनाय नमः, श्रीधराय नमः, ऋषिकेशाय नमः, पद्मनाभाय नमः, दामोदराय नमः, श्रीकृष्णाय नमः, वासुदेवाय नमः, प्रद्युम्नाय नमः, अनिरुद्धाय नमः, पुरुषोत्तमाय नमः, अधोक्षिताय नमः, नरसिंहाय नमः, अच्युताय नमः, जनार्दनाय नमः, उपेन्द्राय नमः, हरये नमः, श्रीकृष्णाय नमः, श्रीकृष्णपरब्रह्मणे नमः। उत्तिष्ठन्तु वदसाचः यदेवं भारतः यदेषां विराजेन ब्रह्मकर्मसमारभेत्। ॐ भूः ॐ भुवः ॐ शिवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ चतुर्वेद्यं भर्गो देवस्य धीमहि जनः प्रचोदयामापोच्यचिरसम्पदं ब्रह्मापूर्वस्वतम्। श्री भगवताग्नेय भगवत्रीत्यंशवे शोकने द्वितीय मुहूर्ते श्री महाविष्णुराग्नेय प्रवर्तमानस्याद्य ब्रह्मणः द्वितीय परार्धे श्वेतवराहकल्पे वैवस्पतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य वायुदिग्भागे महानद्योर्मध्यदेशे अस्मिन् वर्तमानं व्यावहारिक चान्द्रमानेन श्रीप्लवनामसंवत्सरे शुभपक्षे शुभऋतौ शुभवासरे शुभनक्षत्र शुभयोग शुभकरण एवं गुणविशेषणं विशिष्टायामस्यां शुभतिथौ यजमानस्य गोत्रस्य नामधेयस्य यजमानस्य गोत्रस्य नामधेयस्य गौतमशिवोत्रस्य गोपालाचार्यनाम्नस्य सत्यवतीनाम्नस्य यामिनीनाम्नस्य धामिनीनाम्नस्य सहकुटुम्बानां गौतमशिवोत्रस्य मणिरामाचार्यनाम्नस्य लक्ष्मीनरसिंहनाम्नस्य सहकुटुम्बानां गौतमशिवोत्रस्य कृष्णमाचार्यनाम्नस्य सूर्यमणिनाम्नस्य ऐश्वर्यनाम्नस्य हेमन्तनाम्नस्य सहकुटुम्बानां ब्रह्मशिवोत्रस्य मर्दिनाम्नस्य कल्याणीनाम्नस्य अक्षतलक्ष्मीनाम्नस्य रतिकानाम्नस्य सहकुटुम्बानां सनातनवर्गस्य अशोकचार्यनाम्नस्य लक्ष्मी भाईनाम्नस्य संतोष कुमार नाम्नस्य नवज्योतिनाम्नस्य कार्तिकेयनाम्नस्य भानुप्रियानाम्नस्य स्वातिनाम्नस्य सहकुटुम्बानां उपनिधवर्गस्य अशोक यादवनाम्नस्य रूपालीनाम्नस्य कौशिकनाम्नस्य तोरल यादवनाम्नस्य सहकुटुम्बानां सुवर्णशिवोत्रस्य चन्द्रमूर्तिनाम्नस्य वैशालीनाम्नस्य सहकुटुम्बानां पालकुलगोत्रस्य वेङ्कटरमणारेड्डिनाम्नस्य श्रीदेवीनाम्नस्य साईमनस्वीनाम्नस्य साईमनोग्रानाम्नस्य सहकुटुम्बानां जनतावर्गस्य नारायणनाम्नस्य अन्नपूर्णानाम्नस्य प्रजाङ्कानाम्नस्य कृष्णाचार्यनाम्नस्य सहकुटुम्बानां पालकुलगोत्रस्य कृष्णारेड्डिनाम्नस्य उमानाम्नस्य साई प्रीतमरेड्डिनाम्नस्य सहकुटुम्बानां मेरिकिनोलगोत्रस्य शरत्चन्द्ररेड्डिनाम्नस्य सुप्रियानाम्नस्य भगवान् रेड्डिनाम्नस्य शोभानाम्नस्य सहकुटुम्बानां कुर्धनोलगोत्रस्य हर्षवर्धनरेड्डिनाम्नस्य मनीषानाम्नस्य नरसिंहारेड्डिनाम्नस्य हिन्दुमतीनामधेयस्य सहकुटुम्बानां साङ्ख्यांशवर्गस्य श्रीधरनाम्नस्य विजयलक्ष्मीनाम्नस्य श्रीकान्तनाम्नस्य अनुषानाम्नस्य वर्णिकानाम्नस्य श्रीनाथनाम्नस्य स्रवन्तीनाम्नस्य सहस्रं सहकुटुम्बानां कश्यपगोत्रस्य मुकेश जयसिंहनाम्नस्य सोमनाम्नस्य विकासं सहकुटुम्बानां चरकनाथवर्गस्य महिपालरेड्डिनाम्नस्य मञ्जुलानाम्नस्य यशवन्तरेड्डिनाम्नस्य कवितानाम्नस्य सहकुटुम्बानां धवलसेनवर्गस्य मनोचार्यनाम्नस्य सुजातानाम्नस्य कृष्णानाम्नस्य बालाजीवेङ्कटनामधेयस्य सहकुटुम्बानां धामेन्द्रवर्गस्य वेङ्कटरमणानाम्नस्य लक्ष्मीनाम्नस्य सहकुटुम्बानां अभवनस्य वर्धस्य वंशी कृष्णानामधेयस्य हिमजनामधेयस्य सहकुटुम्बानां वैद्युतिमहर्षिवर्गस्य विजयकुमारनाम्नस्य कल्याणीनाम्नस्य विष्णुवर्णिकानाम्नस्य युवान् सूर्यानाम्नस्य सहकुटुम्बानां विदुषल्लवर्गस्य विकासनाम्नस्य पावनीनाम्नस्य लक्ष्मीश्रीनाम्नस्य वैभवनाम्नस्य सहकुटुम्बानां अक्षतलवर्गस्य भानुशङ्करनायडुनाम्नस्य अनीतानायडुनाम्नस्य रवि आनन्दनायडुनाम्नस्य अनीशानायडुनाम्नस्य सहकुटुम्बानां
विगुटपालभद्रस्य मल्लेशन्नामस्य नागमणिनन्दस्य परमेश्वरनामस्य साहित्यानन्दस्य माधवानन्दहगुणमान विपल्लभद्रस्य नागवेङ्कटसन्दीपनन्दस्य मोनिकानन्दस्य ज्ञानचन्द्रानन्दस्य वेङ्कटरमणन्दस्य श्यामलानन्दहगुणमान जनकभद्रस्य नरेशनन्दस्य नारायणनन्दस्य मनेश्वरानन्दस्य सात्विकनन्दस्य मल्लिकनन्दस्य मनमानन्दस्य सहकुटुम्बानां ऐडिपालभद्रस्य बाबूरानन्दस्य शिवकुमारनन्दस्य कृष्णकिरणनन्दस्य विनय कार्तिकनन्दस्य दीप्तिमाधवनन्दस्य शीयानन्दस्य रोहितानन्दकुटुम्बानां वसुपनीलभद्रस्य सत्यनारायणस्य चन्द्रकलानन्दस्य नवीनकुमारनन्दस्य सुनीतानन्दस्य सहर्षानन्दस्य लक्ष्मीनन्दस्य सहकुटुम्बानां यालकुलभद्रस्य मोहन रेड्डिनन्दस्य वाणिनन्दस्य ऋषिकेश रेड्डिनन्दस्य दशकुटुम्बानां चतुर्नाभद्रस्य वेणुगोपाल रेड्डिनन्दस्य उमादेवीनन्दस्य हर्षवर्धन रेड्डिनन्दस्य हरिवर्धन रेड्डिनन्दस्य दशकुटुम्बानां पशुपनीलभद्रस्य शिवप्रसादनन्दस्य स्वातिनन्दस्य सौर्यतेजानन्दस्य सुब्बरानन्दस्य वेङ्कटरमणानन्दस्य सहकुटुम्बानां भारद्वाजभद्रस्य परिणामनन्दस्य शेषनन्दस्य वेङ्कटश्रीकान्तनन्दस्य सहकुटुम्बानां कौण्डिन्यभद्रस्य नरेन्द्रगौडनन्दस्य अनितरामश्रीधरगौडनन्दस्य जयतिवन्दस्य विनयकुमारगौडनन्दस्य अवन्तिकानन्दस्य दशकुटुम्बानां कौण्डिन्यभद्रस्य श्रीधरगौडनन्दस्य राधिकानन्दस्य सौम्यानन्दस्य विजयसाईगौडनन्दस्य श्राव्यानन्द सहकुटुम्बानां कौण्डिन्यभद्रस्य नागभूषणगौडनन्दस्य स्वरूपेणन्दस्य साहित्यजगौडनन्दस्य सङ्गीतानन्दस्य धरकुटुम्बानां जगदाभरणभद्रस्य वेङ्कटरमणमूर्तिनन्दस्य रमणानन्दस्य फल्गुनीनन्दस्य सहकुटुम्बानां रामानुजभद्रस्य सन्दीपनन्दस्य श्रावणीनन्दस्य श्रीहंसनन्दस्य सहकुटुम्बानां भास्करनन्दस्य नागराजनन्दस्य श्रीलतानन्दस्य शिवकुमारनन्दस्य नागानन्दस्य धरकुटुम्बानां रविकुलभद्रस्य चन्द्रमौळिनन्दस्य दुर्गेनन्दस्य अकुलादेवीनन्दस्य कृष्णानन्दस्य धरकुटुम्बानां नागस्य भद्रस्य शान्तिस्वरूपार्चनानन्दस्य प्रभादेवीनन्दस्य यानन्दस्य धरकुटुम्बानां मिथुनकुलभद्रस्य ईश्वरारामं सत्यवचनन्दस्य लोकेशनन्दस्य नन्दितानन्दस्य गुरुधरानन्दस्य मिहिरानन्दस्य किशोरानन्दस्य श्रीलतानन्दस्य निखिलानन्दस्य निखितानन्दस्य गान्धीनन्दस्य निखिलानन्दस्य निधिश्रीनन्दस्य धरकुटुम्बानां आदिराजभद्रस्य सूर्यनारायणमूर्तिनन्दस्य करुणश्रीनन्दस्य सहकुटुम्बानां कौण्डिन्यभद्रस्य कनकराजनन्दस्य सीतानन्दस्य ऋत्विकनन्दस्य साईरक्षितानन्दस्य सहकुटुम्बानां उपनीलभद्रस्य शिवशङ्कररेड्डिनन्दस्य ज्योष्ठानन्दस्य साईशितानन्दस्य अभिनवनन्दस्य सहकुटुम्बानां जिलकरभद्रस्य भवनकुमारनन्दस्य पद्मावती किरणमयनन्दस्य सान्वीनन्दस्य सहकुटुम्बानां वसिष्ठमहर्षिभद्रस्य किरणकुमारनन्दस्य प्रियङ्कानन्दस्य इप्सितानन्दस्य जयरामनन्दस्य सहकुटुम्बानां दक्षिणमहामणिभद्रस्य शङ्करनन्दस्य लक्ष्मीदेवीनन्दस्य मनोहरनन्दस्य भानुतेजानन्दस्य मिहिरानन्दस्य गौतमनामदेवस्य सहकुटुम्बानां मार्कण्डेयभद्रस्य अच्युतानन्दस्य सुवर्णानन्दस्य संहितानन्दस्य चरितानन्दस्य सहकुटुम्बानां भारद्वाजभद्रस्य श्यामशिवदीपकनन्दस्य शिलानन्दस्य श्राव्यानन्दस्य श्रुतिनन्दस्य प्रभादेवीनन्दस्य सहकुटुम्बानां वसिष्ठमहर्षिभद्रस्य साहित्यनिष्ठानन्दस्य श्रावणीनन्दस्य श्रीहान्नामदेवस्य सहकुटुम्बानां मार्कण्डेयभद्रस्य राममोहन रावणन्दस्य वेङ्कटानन्दस्य साईप्रीक्षानन्दस्य प्रीतिनन्दस्य सहकुटुम्बानां चन्द्रकुलभद्रसुमानं ललितानन्दस्य वेङ्कटरमणानन्दस्य सहकुटुम्बानां गौतमभद्रस्य पट्टाभिरावाचार्यनन्दस्य माधवीनन्दस्य सहकुटुम्बानां
भार्गवपुत्रस्य रविचन्द्रनामस्य रामायणानन्दः ब्रह्माणं आग्रेश्वरस्य एयं वंशीनामस्य लक्ष्मीदिव्यानामस्य लक्ष्मीलक्ष्यानन्दः ब्रह्माणं योगरवस्य रवीन्द्रनाथं सुभाषणं निहारकारिणामस्य कार्तिकारिणामस्य रामसंपादिनामस्य नागलक्ष्मीनामस्य ब्रह्माणं कश्यपस्य अनुजानस्य विशानन्दः ब्रह्माणं कश्यपस्य प्रवीण कुमारानन्दस्य उमानन्दस्य ऋत्विकानन्दस्य मानसानन्दः ब्रह्माणं नित्यपटवस्य सरोजिनी भायानन्दस्य भाग्यानन्दस्य श्रीनिवासानन्दस्य कवितानन्दस्य ब्रह्माणं सोमराजोदस्य इंदिराबाईनन्दस्य मोहन शिवकुमारानन्दस्य श्रुतिनन्दस्य विजयकान्तः ब्रह्माणं परिवर्तस्य राजेन्द्रनन्दस्य भीमानन्दस्य गणेशनन्दः ब्रह्माणं प्रसारोदस्य अभिषेकानन्दस्य रेणुकानन्दस्य अधीक्षणानन्दस्य वेदांशनन्दः ब्रह्माणं भारतराजोदस्य दत्तशानन्दस्य उमानन्दस्य विनायकानन्दः ब्रह्माणं मार्कण्डेयवदस्य श्रीकान्तनन्दस्य महेश्वरीनन्दस्य अच्युतानन्दस्य आरुषनन्दः ब्रह्माणं सोलरवदस्य विश्वनाथ प्रताप यादवानन्दस्य रतनानन्दस्य श्रेयांशनन्दस्य नितीश यादवानन्दः ब्रह्माणं पद्मनेश्वरस्य अशोक कुमार नन्दस्य शारदानन्दस्य हरीश नन्दस्य विक्टोरिया नन्दस्य दिया नन्दस्य स्निग्धानन्दः ब्रह्माणं पांडवरवदस्य बालकृष्णानन्दस्य मंजुलानन्दस्य नीरदानन्दस्य तेजस्वीनन्दस्य मेधस्वीनन्दस्य देवांशानन्दस्य ब्रह्माणं बडागढ़ सत्यदेवनन्दस्य मणिकुमारनन्दस्य श्रीगौरीनन्दस्य निष्कानन्दस्य अर्जुननन्दस्य पार्थशारदानन्दस्य रमेश स्वातिनन्दस्य श्रीराम नामदेशतः ब्रह्माणं योगेन्द्रवदस्य दयानन्द यादवानन्दस्य वरलक्ष्मीनन्दस्य बालेशनन्दनन्दस्य नागराज यादवानन्दस्य ब्रह्माणं कुलमानवदस्य रोशननन्दस्य हिन्दूनन्दस्य अक्षतानन्दस्य निष्ठानन्दः ब्रह्माणं कन्नवरवदस्य साईकिरणनन्दस्य प्रतिभानन्दस्य षण्मुखनन्दनन्दस्य सह ब्रह्माणं गोदलवदस्य नृसिंहानन्दस्य विजयलक्ष्मणनन्दस्य चंद्रशेखरनन्दस्य रतानन्दस्य सहब्रह्माणं भूतलपत्रस्य गीतश्रीनन्दस्य राजनन्दस्य चंद्रहासनीनन्दस्य प्रणनन्दस्य सहब्रह्माणं भारतराजोदस्य रतन बालानन्दस्य आनन्दस्य ऐश्वर्यानन्दस्य हर्षितानन्दस्य कार्तिकेयनन्दस्य सहब्रह्माणं जमदग्निमग्रस्य शंकररामनन्दस्य शोभाराजनन्दस्य शिवकुमारानन्दस्य राधिकानन्दस्य गायत्रीनन्दस्य महेशनन्दस्य श्रीयानन्दः ब्रह्माणं कौण्डिन्यमग्रस्य धीरं गौनन्दस्य रानीनन्दस्य वरुण कुमार नन्दस्य गीतानन्दस्य हर्षवर्धनन्दः ब्रह्माणं चन्द्रबालवदस्य हरिप्रसादेशं विजयप्रसादेशं विनीप्रसादेशं ब्रह्माणं परशुरामवदस्य जयकुमारनन्दस्य लता देवीनन्दस्य रुद्रनन्दस्य आर्यानन्दः ब्रह्माणं कौण्डिन्यवदस्य जयरामनन्दस्य परशुराम हरिनन्दः ब्रह्माणं कौण्डिन्यवदस्य वासुपानन्दस्य काव्यानन्दस्य प्रणवीनन्दस्य यशस्वीनन्दस्य धर्मब्रह्माणं वासुवर्णनस्य काव्यानन्दस्य प्रणवीनन्दस्य यशस्वीनन्दः ब्रह्माणं मार्कवदस्य हनुमन्तरावनन्दस्य लक्ष्मीनन्दस्य पार्थनन्दस्य स्वातिनन्दस्य रुक्मिणीनन्दस्य आदित्यानन्दः ब्रह्माणं सनातनमग्रस्य रघुचारिनन्दस्य लावण्यनन्दस्य दीपकनन्दस्य पवननन्दस्य चन्द्रचारिनन्दः ब्रह्माणं सनातनमग्रस्य लोकश्रीनन्दस्य अरुणनन्दस्य व्यञ्जनानन्दस्य देवनानन्दः ब्रह्माणं कोलवरवदस्य कोटीश्वर रामनन्दस्य प्रीतिकुमारनन्दस्य वेंकटसायनन्दस्य अच्युतानन्दः ब्रह्माणं वेंकटसायनन्दस्य अच्युतानन्दः ब्रह्माणं गायकैवदस्य सन्ध्यानन्दस्य गार्ग्यायपत्रस्य सन्ध्यानन्दस्य अभिनन्दस्य
आश्रमं सहकुर्मः पालकेवलस्य सोमयानस्य रूपादेवीनामस्य शरणयानस्य नितीशानस्य विवेशनानस्य सहकुर्मः शोभद्रस्य दैकिरणानस्य हेमलतानस्य देवतानस्य रत्नानस्य सहकुर्मः रूपालोकोत्रस्य सुधाकरणानस्य सरोजनानस्य वंशी कृष्णानस्य हरदिव्यानस्य सरावीनानस्य मयूरनानस्य सहकुर्मः तंगुडूर्गोत्रस्य वरुण कुमार रेड्डी दुष्कर्म दरम्यान मदन मोहन रेड्डी नमस्य बुलक्ष्मी देवी नमस्य साकुरम्मान कौंडिन्यवर्गस्य धनचक्रं मोहन नमस्य राजेश्वरी नमस्य हर्षवर्धन गौंडम सहकुरम्मान सनातनवर्गस्य सिद्धार्थ नमस्य वेद दक्षिण नमस्य शोभा आदि नमस्य साकुरम्मान गुरुपालगोत्रस्य सुधाकर रेड्डी नमस्य तंगुडूर्गोत्रस्य वरुण कुमार रेड्डी नमस्य कृष्ण नमस्य कन्या नमस्य मदन मोहन रेड्डी नमस्य गोलक्ष्मी देवी नमस्य सहकुर्मः कौंडिन्यवर्गस्य धनचक्रमण्डलस्य राजेश्वरी नमस्य हर्षवर्धन गौंडम सहकुर्मः सनातनवर्गस्य सिद्धार्थ नमस्य वेद दक्षिण नमस्य शोभा राणी नमस्य सहकुर्मः मधुरानवर्गस्य राम गोपाल रेड्डी नमस्य श्रावणी नमस्य गोवर्धन रेड्डी नमस्य विजयलक्ष्मी नमस्य सहकुर्मः मार्कण्डेयगोत्रस्य वेणुगोपाल नमस्य वाणीश्री नमस्य विनीत नमस्य प्रत्युष नमस्य सहकुर्मः कुमारवर्गस्य अच्युत रेड्डी नमस्य पद्मा नमस्य राजेश रेड्डी नमस्य अमृता नमस्य सहकुर्मः कृतवालवर्गस्य रविशंकर नमस्य रजनी नमस्य मा महेश्वर नमस्य विजयलक्ष्मी नमस्य सहकुर्मः वसिष्ठवर्गस्य विश्वनाथ रवीन्द्र नमस्य रमणा नमस्य अभिजित नमस्य सहकुर्मः भारद्वाजवर्गस्य मधुनारायणस्य निखिलानन्दस्य सहकुर्मः राजपतिवर्गस्य रमादेवीनन्दस्य मनोजानन्दस्य सूर्यरानन्दस्य सहकुर्मः कौंडिन्यवर्गस्य श्रीहरिहर भास्कर मल्लंराज शर्मानन्दस्य मीनाक्षी देवी नन्दस्य तेजस्विनं सहकुर्मः तंगुडूर्गोत्रस्य संतोष रेड्डी नन्दस्य यशस्वी नन्दस्य नंसने रेड्डी नन्दस्य प्रचित रेड्डी नन्दस्य सहकुर्मः कौंडिन्यवर्गस्य वसंतगौड नन्दस्य साहित्य दीपांकर नन्दस्य नक्षत्र नन्दस्य साहित्य सहकुर्मः मंगळवर्गस्य विराट प्रवीण रेड्डी नन्दस्य चैतन्य नन्दस्य आयुष्य दीपानंद सहकुर्मः शिववर्गस्य सिद्धकुमारं श्रीलालं सूर्यकुमारस्य कार्तिकेयनं सहकुर्मः गौतमवर्गस्य फणिकुमारस्य सौजन्यनन्दस्य वेङ्कटनागेशं सहकुर्मः नागेन्द्रमहर्षवर्गस्य रञ्जितकुमारस्य मनीषानन्दस्य रेखानन्दस्य धीरनन्दस्य ध्रुवनन्दस्य गौतमकुमारं सहकुर्मः शैलकुलवर्गस्य राजेन्द्रनन्दस्य सूर्यकानन्दस्य शिवरामकृष्णप्रसादनन्दस्य बालाजी प्रसादनन्दस्य कलावतीनन्दस्य सहकुर्मः नंदेगोत्रस्य वीरवेंकट सत्यनारायण वर्मनन्दस्य वाणीनन्दस्य सुगन वर्मानन्दस्य लक्ष्मी श्रुतिनन्दस्य अयानन्दस्य ऋषीनन्द सहकुर्मः वरिष्ठवर्गस्य वेंकट सौराजनन्दस्य शिल्पानन्द दियानन्दस्य अर्जुनन्दस्य सहकुर्मः देवद्रवर्गस्य जगन्मोहन दानन्दस्य भावनानन्दस्य साईमानसनन्दस्य भारतीनन्दस्य सहकुर्मः राजनाथगोत्रस्य श्री कल्याणनन्दस्य सुधाराणीनन्दस्य श्री वैष्णवनन्दस्य सहकुर्मः रेणुनगरस्य अश्विन रेड्डिनन्दस्य पावनीनन्दस्य टीना रेड्डिनन्दस्य रेहान शेट्टनन्दस्य सहकुर्मः
पीतलवर्गस्य राकेष्टांश धर्ममानं कोणालवर्गस्य दुर्गा प्रसादनांश सुब्बलक्ष्मणं धर्ममानं सुब्बलक्ष्मण यशवंत वेंकट साई कुमारंश शामिका गौरी प्रियानं धर्ममानं सुवर्णसर्वत्रस्य अग्निमित्राणांश श्रुतिनांश महाराष्ट्रांश ज्ञानेश्वरांश रत्नमालानांश धर्ममानं परिवर्तस्य अरुण कुमार नामस्य बबीता नामस्य गुणाध्या नामस्य गुणवर्धनं सहकुमारं परिवर्तस्य अनिल कुमार नामस्य सत्य सत्तान श्रीकरण जवांशनं संजयनं सहकुमारं परिवर्तस्य मोहन रेड्डी नामस्य सुचिता नामस्य श्री लवणेश नामस्य श्री लक्षणा नामस्य राजा रेड्डी नामस्य सहकुमारं कमंडलवर्तस्य रंगैव नामस्य मंगम्मा नामस्य साईराम गौनम सुलसेन सहकुमारं श्रीसैलवर्तस्य वेंकट पुरुषरं कार्तिक नामस्य मधुमानंस्य महालक्ष्मी साहित्यानंस्य श्रीनिवासन सत्यवादनं सहकुमारं काव्यवर्तस्य राधेयानंस्य संयमानंस्य कृष्णानंस्य गंगावरणंस्य श्रीकानंस्य मुरळीनंस्य जोशानं सहकुमारं गजिगानवर्तस्य राधाकृष्णनंस्य ममतानं दीपकनंस्य वैखरीनंस्य वेंकटरामनंस्य लीलानं सहकुमारं भगवद्वर्तस्य श्रीकान्तनंस्य ममतानंस्य श्रेयानंस्य मुकुन्दं सर्वदानं सहकुमारं औलिन्यवर्गस्य श्रीनिवासैलंस्य कृष्णमण्डलस्य ऋषिकेशं श्रीलक्ष्मणश्रीयं लक्ष्मणंस्य नवीनसभिज्ञानं सहकुमारं भारतीयवर्गस्य उदयनामस्य हेमवर्धनस्य विचारसायिन्द्रनामस्य भार्गवीनामस्य हरभाषणामस्य सुरतेजानामस्य सहकुमारं कौलिन्यवर्गस्य श्रीधरवानामस्य विवेकानन्दस्य हर्षवर्धनामस्य परिणयनामस्य सहकुमारं यशचक्रवर्तस्य प्रभाकरेणामस्य वाणिश्रेणमस्य नाग ईश्वरेणांस्य सहकुमारं कौलिन्यवर्गस्य नरसिंहानांस्य मैत्रिणांस्य लक्ष्मणस्य गीतानांस्य वेदानांसारस्य सहकुमारं पुलिवर्गस्य वेंकटेश्वरनामस्य वेंकटरत्ननामस्य रमेशनामस्य सहकुमारं धर्मवर्तस्य श्रीनिवासनामस्य मोदनामस्य राहुलनामस्य रमेशनामस्य धर्मकुमारं परिचन्द्रवर्तस्य वेंकटेश्वरनामस्य लक्ष्मीनामस्य वेंकटसायिचन्द्रनामस्य धर्मकुमारं राहुलवर्तस्य विजयकुमारनामस्य नागलक्ष्मणस्य संतोषकुमारनामस्य अनुजनामस्य साम्यनामस्य श्रेयानामस्य श्रीरायकरनामस्य राजेश्वरनं सहकुमारं साईकरनामस्य राजेश्वरनं सहकुमारं कुण्डकुलवर्तस्य नागराजनामस्य कृष्णकरनामस्य विजेतनामस्य अखिलनामस्य ब्रह्माण्डं सहकुमारं गिरिराजवर्तस्य श्रीनिवासरावनामस्य धनलक्ष्मणस्य आरोग्यानामस्य पार्थसारनामस्य सहकुमारं कौंडिन्यवर्तस्य सुनीलनामस्य श्रीकलानामस्य धीरजनामस्य रञ्जनानं सहकुमारं वेङ्कटेश्वरस्य विजयगोपालनामस्य लक्ष्मीकुमारनामस्य शरत्चन्द्रनामस्य लास्यानां सिद्धाञ्जयेन्द्रनां सहकुमारं श्रीनन्दवर्तस्य नागभूषणामस्य हरितनामस्य वीरेन्द्रनामस्य सुमनश्रीनामस्य अश्वत्थनामस्य अनीशनामस्य आद्यानामस्य यांशं सहकुमारं वेपवर्तस्य कुमारबाबुनामस्य प्रशान्तनामस्य दुर्वेदकुमारनामस्य वेङ्कटरामनामस्य आनन्दमानं सहकुमारं संगमवर्तस्य अंशुकण्डनामस्य पद्मवर्तनस्य हरिप्रसादनामस्य मङ्गलानामस्य रघुनाथनामस्य सुमतिराजस्य ज्योत्स्नाप्रियानामस्य देवीशानं सहकुमारं वैडबालवर्तस्य अमरेन्द्रनामस्य लिङ्गारेणांस्य वसुमतीनामस्य विजयभास्करेणांस्य हरिप्रसादनामस्य मन्दिरेणां सहकुमारं केनसेट्लवर्तस्य किरणकुमारनामस्य माधवनामस्य चिन्मयादित्यनामस्य लिङ्गनामस्य सुभद्रानां सहकुमारं बालवर्तस्य लिङ्गं नामस्य लावण्यनामस्य चन्द्रानामस्य मणिहासनं सहकुमारं चण्डीश्वरवर्तस्य विवेकानन्दनामस्य लीलावतीनामस्य विक्रान्तनामस्य पद्मिनामस्य मनस्विनामस्य हर्षिन्नं सहकुमारं भीमावर्तस्य माधवीनां सहकुमारं दराडवर्तस्य शेखरनामस्य ललितनामस्य दीक्षानां सहकुमारं कपिलमहेश्वरस्य राजेश्वरनामस्य उत्पलामस्य अभिषेकनामस्य श्रीप्रियानां सहकुमारं
गोत्रस्य वेंकट गोपाल कृष्णमूर्तिनं नित्यवासनानन्दनं च वेंकटसूर्य अच्युतनामसुपर्णं च लीलाहरिप्रियनं च सहकुटुम्बानां मार्कण्डेयगोत्रस्य श्रीनिवासनं च मारुतिनं च लक्ष्मीकान्तं सहकुटुम्बानां विशेषणं ऋतिकानं सहकुटुम्बानां भार्गवगोत्रस्य वंशी कृष्णानं च ललितानं सहकुटुम्बानां पट्टाभिरामारणस्य बालसरस्वतीरस्य रविकुमारस्य सहकुटुम्बानां कासपथोदस्य लक्ष्मीनामस्य आदित्यनामं सहकुटुम्बानां रेचलवदस्य नरसयानं च रवितनं च वरुणकुमारस्य तरुणनामस्य मन्दनामस्य सहकुटुम्बानां लक्ष्मीन्द्रगोत्रस्य सुब्रह्मण्यनामस्य पल्लवीनामस्य नाग्यश्रीनामस्य साईचरणं सहकुटुम्बानां विनकुलगोत्रस्य श्रीनिवासनं दिव्यानामस्य वरुणतेजनं सहकुटुम्बं चण्डीश्वरगोत्रस्य अशोकनामस्य प्रेमरतनस्य राहुलं च राकेशं सहकुटुम्बं श्यामरानमस्य निर्मलाकुमारनं दिवाकरनमस्य अनितानं सहकुटुम्बं बसवेश्वरगोत्रस्य रमेशकुमारनमस्य सुवर्णनमस्य कार्तिकनं सहकुटुम्बं तुंगजलगोत्रस्य कृष्णयनमस्य निर्मलानमस्य शिवानिनं सहकुटुम्बं आत्रेयगोत्रस्य आदित्यनं च निहारिकानं सहकुटुम्बं जयगोत्रस्य श्रीधररेड्डिनमस्य प्रसन्नलक्ष्मणस्य जोषिकनमस्य जयेश्वरिनं सहकुटुम्बं चोटोलगोत्रस्य महेन्द्र यादवनमस्य उमाराणिनमस्य स्नेहानं च ऐश्वर्यनमस्य मनोजनमस्य मल्लिकार्जुनमस्य पद्मनं सहकुटुम्बं कौशिकगोत्रस्य अलोककुमारनमस्य संगीतकुमारनमस्य हिमाननं प्रियांशुनं सहकुटुम्बं श्रीवत्सगोत्रस्य सूर्यकुमारनमस्य उषानं च महाजनमस्य संदीप नामधेयस्य सहकुटुम्बानां जनार्दनगोत्रस्य बालानां जनाभवनस्य आनन्दनां सौजन्यनमस्य सौजन्यनां धनश्रीलाक्षिनं च लवनविकाश्रीलाक्षिनं सहकुटुम्बानां आनन्दगोत्रस्य रतनं च राजेश्वरनं सहकुटुम्बानां महेन्द्रगोत्रस्य नरसिंहरावणं च सप्तमं च लक्ष्मीकान्तं च हेमन्तं च लक्ष्मीदानं च शारदानं सहकुटुम्बानां वेङ्कटेश्वरगोत्रस्य वेङ्कटरेड्डिनं च श्रीदेवीनं च मनोजनं सहकुटुम्बानां रेचलगोत्रस्य राघवेश्वरानं च रामादेवीनं च रमादेवीनं च रविकृष्णनं च जयादेवीनं च तन्मनागसायिश्रीनं च सहकुटुम्बानां चक्रवर्तस्य वेणुमाधवनन्दस्य मोहिनीशान्तिनं नित्यसायिश्रीनं जयत्रसायिश्रीनं सहकुटुम्बानान्तरश्वर्तस्य श्रीनिवासनामस्य मञ्जुलानं सायकृष्णं सज्ञानं सहकुटुम्बानां काशोदशस्य निखिलनामं रमेशानं सहकुटुम्बानां बालप्रभाकरस्य महेन्द्ररेड्डिनमस्य गीतानामस्य ऋषिकरेड्डिनं सहकुटुम्बानां चण्डोजुवर्गस्य रवीनामस्य रवीनामस्य अविनाशनन्दस्य वीरस्वामीनन्दस्य लक्ष्मीनं सहकुटुम्बं शिवगोत्रस्य शङ्करराजनन्दस्य श्रीरथनं स्वाङ्करनं शिवायनं सहकुटुम्बानां मुनिकागोत्रस्य वेङ्कटनारायणनन्दस्य सतीशामिनं च योगिराजनन्दस्य श्रीनिवासनन्दस्य मोहिनीनं सहकुटुम्बानां मार्कण्डेयगोत्रस्य वीरवेङ्कटवरप्रसादनन्दस्य नागदेवतेश्वरनन्दस्य लावण्यनन्दस्य सत्यवते नामधेयस्य सहकुटुम्बानां गार्गीगोत्रस्य रामारणस्य उमावतीनं सुरेशं वचनस्य हरीशानस्य स्वाधीनस्य कोटेश्वरचन् बयట कोटेश्वर मनस्विनन्दस्य पट्टुतग अम्मवारी पाडल पट्टी जाले अन्य संकेत तो मनस्विनन्दस्य हिरण्यानन्दस्य दिनेशनन्दस्य सहकुटुम्बानां गार्गीगोत्रस्य रामारावणस्य उमावतीनं सुरेशनन्दस्य अर्चनन्दस्य हरेशनन्दस्य स्वाधीनन्दस्य मनस्विनन्दस्य हिरण्यानन्दस्य दिनेशं सहकुटुम्बानां पशुपतिगोत्रस्य
वरुण कुमार नामस्य हारिकानन्दस्य सरोजिनी देवी नामस्य सहकुटुम्बानां वरलक्ष्मी भद्रस्य गंगाधररावनन्दस्य वसन्तकुमारी नामस्य देवी संयुक्तानां सहकुटुम्बानां कौंडिन्य महर्षि भद्रस्य अमरनाथ नामस्य नीलिमा नामस्य नित्यानन्दस्य ऋत्विक नामस्य सहकुटुम्बानां काश्यपस्य लक्ष्मी कुमारी नामस्य सतीशां दुर्गा रजनां सहकुटुम्बानां కింద అక్కడ పెట్టండి వస్తున్నా लक्ष्मी कुमार बालराजनामस्य रजितानामस्य अक्षतानामस्य गायत्र्यानां मार्कण्डेयस्य महेश्वरनामस्य श्रीलतानामस्य रोहितनां पद्मलगोत्रस्य पशुकुलगोत्रस्य विश्वनाथनामस्य स्वरूपानामस्य मनोप्रेमनामस्य सबलानामस्य नागेन्द्रनामस्य नितिनकुमारनामस्य वेंकटरेड्डिनामस्य वरदनामस्य विनयरेड्डिनामस्य हरिनाथनामस्य परमेश्वरनामस्य वेंकटहर्षितानामस्य लोहितस्य वेंकटअभिरामनामस्य मंजिरेड्डिवरस्य नरसिंहनामस्य नरसिंहनामस्य नवीनानन्दस्य विजयकुमारनामस्य हेमन्तकुमारनामस्य महेन्द्रवरस्य शंकरनामस्य पद्मनामस्य नवीननामस्य द्रविडनामस्य गौंडिन्यवर्गस्य पल्लवीनामस्य षण्मुखनामस्य चतुर्थनामस्य वादिनामस्य सतीशानामस्य सतीशानामस्य ऋत्विजनामस्य सुवर्णनामस्य अर्धशनामस्य हरिनामस्य द्रविडनामस्य गौंडिन्यवर्गस्य प्रतापनामस्य रुक्मिणीनामस्य शशाङ्कनामस्य रम्यानामस्य चतुर्वेदनामस्य हे त्रिपुरसुन्दरीनामस्य अगुणमानस्य भगवतस्य गंगाधरनामस्य माधवनामस्य दयानन्दस्य अगुणमानस्य कौंडिन्यवर्गस्य पारिजातनामस्य वेंकटेशनामस्य मंजुलानामस्य लक्ष्मीप्रसन्ननामस्य सहकुटुम्बानां भिक्षुमाश्वतस्य सत्यनारायणस्य उमादेवीनामस्य वरुणकुमारनामस्य दिव्यानन्दस्य आद्यनामस्य जवानामस्य सहकुटुम्बानां कौंडिन्येश्वर महर्षिवर्गस्य प्रकाशं चन्द्रकलानामस्य विष्णुवर्धनामस्य धनलक्ष्मीनामस्य सहस्रनामस्य सहकुटुम्बानां गणपतिगं ममामहे कविं कवेन उपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नाथवेदनादनं प्रणमादेवी सरस्वते वाजेवरवाजने वदे धेनामविप्रजवतो श्रीमन्महागणाधिपतये नमः महासरस्वत्यै नमः आदित्याय च सोमाय मङ्गलाय बुधाय च गुरुसुकृतनेभ्यश्च राघवे केतवे नमः आदित्यादिनवानां ग्रहाणां देवताभ्यो नमः हरिः ओम् प्लेट पेटी ओम श्रीगुरुभ्यो नमः हरिः ओम दीपाराधनजय नमः ओम बुद्धेभ्यः असोगस्यमयमावः जीवनं च दिशामिदः साचन्द्रवर्तसंयुक्तं महेन योजितं मया पुराणं कलन्देवं त्रैलोक्यनिवरावः पद्यादीपं प्रयस्यामि देवाय परमात्मने ज्योतिर्नमोस्तुते ओम विष्णुनमो वेदानि प्रवाचन जपादिवान समेत जागं योगस्कवाय दत्तरकं तदसं विधिक्रमाणं त्रेधाविनाय विष्णुराणं विष्णाः कृष्णमसे विष्णास्त्रे एतो विष्णास्य दश विष्णाः ब्रह्मश्री नामश्रीनाय एत्वा पदस्य प्रेमविभागस्य नरो यत्र देवै भवन्ते गुरुक्रमस्य दैवन्दरिता विष्णोः पदे परमे तदद्विष्णुस्तवदेवीर्याय भगवानवेमुखजलोगिरिश्च यस्यानुशत्रसुविक्रमणे स्वदिक्षेतु भुवनानि विश्वाः अमर्तोदय
दीपस्थले अक्षतान् निक्षिप्य नमस्कारान् समर्पयामि दीपस्थले अक्षतान् निक्षिप्य नमस्कारान् समर्पयामि श्रीगुरुभ्यो नमः हरिः ओम् నిత్య పూజ మెంబర్స్ అందరూ కూడా ఈ కార్తీక మాసంలో ఒకరోజు ఈ సాయంకాలం దీపావళిలో కూర్చోవచ్చు. మీరు ఇప్పుడు కూర్చునేది పేరు రాయించుకోండి అమర్దీప్ మీద. దీనికేమి టికెట్ ప్రత్యేకంగా ఏమీ లేదు. మీరు నిత్య పూజ నంబర్ అయ్యుంటే కాదంటే నెలగా 300 పెట్టే నంబర్ అయ్యుంటే కాదండి. అక్షర చేస్తే కిందకెళ్ళవండి. ఏం చేస్తారు ఆయిల్ కాంటాక్ట్ వాళ్ళు చెప్పుదా ఏం కంగారు పడదు. తీసుకోండి. ఓం దేవదేవతాభ్యో నమః అలంకరణార్థం అధిరాజోనమితి కుంకుమాన్ని సమర్పయామి దీపస్థలే అక్షతాన్ నిక్షిప్య నమస్కారాన్ సమర్పయామి దీపస్థలే అక్షతాన్ నిక్షిప్య నమస్కారాన్ సమర్పయామి శ్రీ గురుభ్యో నమః హరిః ఓం కృష్ణ నమః శ్రీ గురుభ్యో నమః హరిః ఓం తస్మిన్ తన్మయ తెలుకోండి. ఓం అపవిత్ర పవిత్రవ సర్వగస్తాంగరవ యస్మరే పుండరీకాక్షం సభాయాభ్యంతరశుద్ధి తీసేది సభాయాభ్యంతరశుద్ధి పుండరీకాక్షాయ నమః తస్మిన్ తన్మయ తెలుకోండి. చెయ్యి కడుపున 3 సార్లు నీళ్లు తాగండి. అసౌభక్ష్యాయ చెయ్యి కడుపున 3 సార్లు నీళ్లు తాగండి. అసౌభక్ష్యాయ అరుణ్యం కేశవాయ స్వాహ నారాయణాయ స్వాహ మాధవాయ స్వాహ గోవిందాయ నమః విష్ణవే నమః మధుసూదనాయ నమః దుర్విక్రమాయ నమః వామనాయ నమః శ్రీధరాయ నమః ఋషికేశాయ నమః కల్పనాథాయ నమః దామోదరాయ నమః శ్రీకృష్ణాయ నమః వాసుదేవాయ నమః పూర్ణిమాయ నమః అనురుద్ధాయ నమః పురుషోత్తమాయ నమః లోకప్రియాయ నమః నరసింహాయ నమః అధికాయ నమః విరాజాయ నమః ఉపేంద్రాయ నమః హరయే నమః శ్రీకృష్ణాయ నమః శ్రీకృష్ణ పరబ్రహ్మణే నమః. ఓ టేబుల్ వేసేసేది చిన్నది పుష్టి పెట్టి చక్కే శ్రీకృష్ణ పరబ్రహ్మణే నమః. అక్షతం తీసుకుని పాత్రలు చూసి మనకు వేసుకోండి. ఓం బుద్ధిశక్తో గౌరవిజాయ ముక్కు పుచ్చుకోండి. ఓం భోగ ఓం భువ భోగం శుభ ఓం మహ ఓం జన ఓం తపః ఓం సత్యం ఓం తత్సద్రువేణ్య భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్ దీసేతు మా భోజ్యోతి స్వరూపం కర్మఫలస్వరం భగవద్విజ్ఞాయ భగవద్గైంకర్యార్థం శుభే శోభనే ముహూర్తే శ్రీ మహావిష్ణుః రాజ్ఞేయ ప్రవర్తమాన సత్య బ్రహ్మణః ద్వితీయవరాధే శ్వేతవరాకల్పే వైవస్వతమన్వంతరే కలియుగే బ్రహ్మపాదే జంబోద్వీపే భరతవర్షే భరతఖండే మేరోః దక్షిణదిగ్భాగే శ్రీశైలస్య వాయువ్యదిగ్భాగే మహానద్యోల్పజలేశే భాగవత్సన్నిధో శ్రీదేవి పోచమదేవతా పార్థనిధో భవానీ శంకరస్వామి దేవతా పాదసన్నిధో భగవత్సన్నిధో అస్మిన్ వర్తమాన జవహారిచంద్రమానేన జవహారిచంద్రమానేన సవనామ సంవత్సరే దక్షిణాయనే శరదృతువో శరదృతువో కార్తీకమాసే శుక్లపక్షే పంచమ్యాం వాసరః వాసరస్థో జయవాసరే శుభనక్షత్రే శుభయోగే శుభకర్ణే ఏవమణ విశేషణ విశిష్టాయాం సుమృతం శ్రీమాన్ గోత్రస్యనాం దైస్యాస్తి దేవి గోత్రదేవతా సర్వేషాం భక్తజనానాం సంపూర్ణ అభిలాషేన విద్యత్వం గోత్రేణ మహిమానస్య గోత్రస్యనాం దైస్య సౌరస్య గోత్రస్య మనోచార్యానాం దైస్య సుజాతానాం దైస్య కృష్ణానాం దైస్య భారతీభగనాం దైస్య సహ కుటుంబానాం సంపూర్ణ ఐరారోగ్య సిద్ధ్యర్థం అందరూ నమస్కారం చేసిన గోత్రం పేరు చెప్పుకోండి. యజమానస్య గోత్రస్య నామధేయస్య ధర్మపత్న్యాః సప్తపుత్రికా పుత్రస్యైవ సహ కుటుంబానాం నమస్కారం చేసుకొని చెప్పండి. మమ సహ కుటుంబానాం క్షేమ స్థైర్య విజయ అభయ ఆయుః ఆరోగ్యత సిద్ధ్యర్థం ధర్మ అర్థ కామ మోక్ష చతుర్విధ పురుషార్థ ఫల సిద్ధ్యర్థం ప్రత్యేకం కార్తీకమాస పర్యంతం విద్యా ప్రాతకాల రుద్రాభిషేక సహిత రుద్రహోమ అనంతరే సాయంకాలే ఆకాశదీపదేవత ఆరాధనం కరిష్యే. ఆకాశదీపదేవత ఆరాధన సమయే బ్రహ్మదః దీపదేవత ఆరాధనం కరిష్యే. తదంగ కలసారాధనం కరిష్యే. కలసే కలస్మృతః ఓం ద్రవిణాదా ద్రవిణసహస్రస్య ద్రవిణాదా
महागणाधिपति देवताः प्रार्थना नमस्कारान् समर्पयामि। अनन्तरे दीपदेवताभ्यो नमः। ओम बुद्धिभ्यः पार्श्वयो दीपानुद्दीप्यो अथ बुद्धिभ्यः दीपानुद्दीप्यः ओम बुद्धिभ्यः सुजातवेदो अवगन्तुर्मम वसोगस्मयमावह जीवनञ्च दिशोऽभिसः साचन्द्रवत् संयुक्तं वर्णिना योजितं मया गृहाणमङ्गलं देवं त्रैलोक्यनिमिरामहं पत्या दीपं प्रयच्छामि देवाय परमात्मने त्राहिमान्तर्गाद्वारा दिव्यज्योतिर्नमोऽस्तुते देवदेवताभ्यो नमः। देवदेवताभ्यो नमः। अलंकरणार्थम् हरिद्रावृत्ति कुंकुमानि समर्पयामि। दीपस्थले अक्षतानि निक्षिप्य दीपंदरक अक्षंतरे नमस्कारं చేసుకోండి। दीपस्थले अक्षतानि निक्षिप्य ఒక పుష్పం తీసుకోండి। ధ్యానం సర్వమంగళమాంగళ్యే శివే సర్వార్థసాధకే శరణ్యే త్ర్యంబకే దేవి నారాయణి నమోస్తుతే। देवदेवताभ्यो नमः। देवदेवताभ्यो महालक्ष्मीदेव्यै नमः। ध्यायामि ध्यानं समर्पयामि। अक्षतपूजयामि आवाहयामि नवरत्नाकृत सिंहासनाधनिधे अक्षतानि समर्पयामि। రెండు నీళ్ళు ఇక్కడ జల్లండి పాదయో ఆర్జం సమర్పయామి। అక్షరయో అర్ఘ్యం సమర్పయామి। ముఖే ఆచమనీయం శుద్ధోదక స్నానం తథా ఆచమనేయ సమర్పయామి। అక్షతపూజయామి ఇమం వస్త్రాణి వే వసావసా దైవాస్మితా మంత్రవో సర్గాః वाजन्तिमन्तानि स्तोतेन दावरणासतेन भास्करीकं समर्पयामि। यज्ञोपवीतं परमं पवित्रं समर्पयामि। गन्धं पूजयामि। गन्धद्वारान्तरावृतानि नित्यमुष्टां అది ఇవ్వలేదు మళ్ళీ స్క్వేర్ది దీపం సింగిల్ దీపం కవరింగ్ కవరింగ్ ఉంది కాబట్టి కొంచెం టైం పడుతుందండి కొంచెం అనుకున్నారు నేను వేసేయండి జాగ్రత్త ఓపెన్ చేసేయండి తీసేయండి ఆయిల్ ఉంది ఆయిల్ ఉంది ఆయిల్ కొంచెం అంటు కూడా అంతా ఇస్తే మళ్ళీ దిగానే కదా ఆయిల్ దిగానే కదా టైం श्री आवाय देवताभ्यो नमः। देवदेवताभ्यो नमः। अथ गन्धं पूजयामि। गन्धद्वारान्तरादृशां नित्यपुष्टाङ्गलेशनम् ईश्वरेण सर्वभूतानां दामिनोपयेचय दिव्यश्री चन्दनं समर्पयामि। पशुपु कुङ्कुमपूजयामि। हरिद्राजं संयुक्तं कुङ्कुमं नामदायकं गृहाण परमानन्द परमेश्वरि नमोस्तुते। हरिद्राजं कुङ्कुमान् समर्पयामि। पुष्पं पूजयामि। निमासं श्रेष्ठानि पुष्पादिवासना भूता ब्रह्म पवित्रेण भूता सूर्यस्य वैष्णवे पुष्पं समर्पयामि। चैमन्तिकावकुलचम्पक बाटलाब्ज वृन्नागजाति कल्वेदसाल पुष्पै गल्वप्रवाळ तुलसीद्रमल्लिका पुष्पां पूज्यां जतिश्रमे श्री आवाय देवताभ्यो नमः। पशुपु कुङ्कुमा पूज्यस्तं निवं वं वं प्रज्योत्याय नमः। विद्युत्याय नमः। विद्याय नमः। सर्वभूतप्रदाय नमः। श्रद्धाय नमः। विभूत्याय नमः। सर्वभूताय नमः। परमात्मनाय नमः। वाचाय नमः। पद्मादयाय नमः। पद्माय नमः। पद्माय नमः। स्वाहाय नमः। स्वाहाय नमः। खुदाय नमः। धन्याय नमः। रम्याय नमः। लक्ष्मीय नमः। देवताय नमः। भावजय नमः। आदित्याय नमः। दिव्याय नमः। दीप्ताय नमः। उदयाय नमः। वरदाय नमः। कमलाय नमः। कान्ताय नमः। कामाक्षय नमः। गौतमवाय नमः। नगरवदाय नमः। बोधाय नमः। नगाय नमः। देवलोहाय नमः। भोगाय नमः। बोधाय नमः। दीप्ताय नमः। लोकनाथन्याय नमः। धर्मनिलयाय नमः। करुणाय नमः। लोकमात्रय नमः। बुद्धाय नमः। पद्महस्ताय नमः। पद्माक्षय नमः। पद्मसुन्दराय नमः। पद्मोधराय नमः। पद्मोदयाय नमः। पद्मालधराय नमः। दर्जय पद्मन्याय नमः। पद्मन्याय नमः। मेघनाय नमः। पद्मनाय नमः। प्रभाय नमः। चतुर्भुजाय नमः। इंद्राय नमः।
गोविंदाय नमः पुरुषोत्तमाय नमः अधोक्षजाय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमः अगोत्रलिङ्गं धूपम् आदि पड़े కదా ओम द्वैपमनपंच भेदविजयनाना गन्धेश्वरविनः आग्रयस्वदेवानां ध्रुवं प्रतिदिदाय स्वयमेव इदामिरुणे महिमस्वभावोपादां विद्यते ब्रह्मणात्मकमासीत् गन्त्राले ब्रह्मणात्मकमासीत् भेदविजयनाना गन्धेश्वरविनः आग्रयस्वदेवानां ध्रुवं धूपमागापयामि दीपानि च अवायुदेवता प्रत्यक्ष दीपं दर्शयामि धूपदीपानन्तरं तथा आचमनेयं नीलवर्णं పెట్టండి धूपदीपानन्तरं तथा आचमनेयं समर्पयामि नैवेद्यं ओं भूर्भुवस्सुवः नील जलंడి ओं नैवेद्यं ओं भूर्भुवस्सुवः तस्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् तत्सवितुर्वरेण्यं प्रचोदयामि अमृतत्वं वस्त्रमदे ओर्चेश्वरं बलगं भवामि महावायुदेवता दीपदेवता नमः धावां मधुरफल नैवेद्यं विभिन्नने सर्वं प्रणाय स्वाहा प्राणाय स्वाहा ज्ञानाय स्वाहा दानाय स्वाहा समानाय स्वाहा नील जल देवानि समर्पयामि अमृतार्थं समर्पयामि हस्तभूषालयं पादभूषालयं पुनः आचमनेयं समर्पयामि दीपदेवताः कर्पूरं ताम्बूलं चक्रमे ताम्बूलं चक्रमे फलितुमे चेतां क्षेत्राणि कर्पूरं ताम्बूलं समर्पयामि हार వెలిగించండి ఓం మంగళ నీరాజనం మంగళ నీరాజనం ఎందుకు రెండు వేసారు మంగళ నీరాజనం ఓం వేదాహ ओम वेदाहमे वेदाजं ओम वेदाहमे पुरुषन्नहन्नमा देववन्दनं भगवान् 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 वेदस्य वेदानामानि विश्वासुरनिधास्ते गतिनीलजुजनमय देवता आनन्दकर्पूरमङ्गल नेदानन्दव्यामुदा आनन्दव्यामि नमः पार्वतीपतये हर हर महादेव हर शम्भो शंकर जय बोलो महालक्ष्मी माता की जय जय बोलो बोयनपल्ली पोचम्म माता की जय अनंतरे मंत्रपुष्पम ओम पुष्पं తీసుకోండి రాజాధిరాజ హృదయ రాజనే నమః వై స్వర్ణాయ నమః స్వర్ణేకామంగళ గమాయ భయం కామేశ్వర వై శ్రవణోదాతోక భైరాజ వై సునాయ మహారాజాయ నమః ఓం బ్రహ్మ ఓం తద్వాయ ఓం తదాత్మా ఓం తత్సత్యం ఓం తసర్వం ఓం తద్గురోత్తమః తస్సర్వోదే సుహాజాం సమోదజాతం యజ్ఞాస్వం విషట్కారస్వం తస్వరం విష్ణుస్వం బ్రహ్మస్వం ప్రజాపతిర్నః భోజ్యదేవం బ్రహ్మస్వం నితాం సర్వవిద్యానాం సర్వభూతానాం బ్రహ్మాదిర్బ్రహ్మణాది బ్రహ్మాశివోం అప్సరా శివోం వేదోక్తసూనం నిత్య మంత్రపుష్పం సమర్పయామి దేశించే మూడు ప్రదక్షిణాలు చేయండి యానికాని ప్రదక్షిణం యానికాని భావాన్ని జన్మాంతర ఉదాహరణ కామితాన్ని భక్తించే ప్రదక్షిణం పదే పదే పాపోహం ధర్మాణం భావాన్ భూస్భవాన్ రాజమాన్ యాదేవాంతర నాగమస్త నిధా సదన్నాసీతమేవ సర్వం మమ తస్మాత్ కారుణ్య భావేన రక్ష రక్ష పరమేశ్వరి ఆత్మపురుష నమస్కారం సమర్పయామి సాష్టాంగ నమస్కారः ఉదగాభ్య మనసా వృత్తాభ్యాగరాభ్యాగర్ణాభ్యాం ప్రణామం యజ్ఞాంగోచ్యతే సాష్టాంగ నమస్కారం సమర్పయామి లెంపలేసుకోండి అపరాధ నమస్కారం సమర్పయామి లెంపలేసుకోండి అపరాధ నమస్కారం సమర్పయామి अपराध नमस्कारान् समर्पयामि अपराध नमस्कारान् समर्पयामि अक्षत తీసుకోవడమా చెప్పండి మంత్రహీనం క్రియాహీనం భక్తిహీనం పరమేశ్వరి యద్భోజితం మయా దేవి పరిపూర్ణం తదస్తు మే విశేషేణ ఆవాహన షోడశోపచార పూజయత భగవాన్ భగవతి సర్వాం దేవదేవతా సుప్రేత సుప్రసన్నవరదం భక్తు ఏతత్ఫలం సమృద్ధి దేవదేవతా పాదుకా అర్చనమస్తు తథాస్తు సహస్ర పరమా దేవి శతమూల శతాంకుర సర్వగుణ హర్తుమే పాపం దుర్భాగ్యస్వప్ననాశిని నమః పార్వతీపతయే హర హర మహాదేవ హర శంభో శంకర
పసుపు కుంకాలు ఫ్రిడ్జ్లో పెట్టుకోండి. పసుపు కుంకాలు ప్లేటు ఆహారం తీసుకోండి. ఆహారం తీసుకోండి. ఒక గంట తీసుకోండి. గంట అలాగే పూలు తీసుకోండి. కొబ్బరికాయలు తీసుకోండి. అరవస్తున్నాయి అరవై కొనుక్కొచ్చాను. వాసన తెలుస్తుంది తేడా. ఏ వాసన వస్తుంది చూసి చెప్తాను. చూసి వాసన తెలియట్లే. సామాన్ తీసుకోండి. జై జై శంకర హర హర శంకర శంకర హర హర శంకర జై జై శంకర హర హర శంకర జై జై శంకర హర హర శంకర జై జై శంకర जय जय शंकर हर हर शंकर जय जय शंकर हर हर शंकर जय जय शंकर हर हर शंकर नमः नारायण स्वाहा माधवाय स्वाहा गोविंदाय नमः पूर्वसंकल्प प्रकारेण यजमानस्य गोत्रस्य नामधेयस्य गौरवपुत्रस्य मनोचारिणामधेयस्य सुजातानामधेयस्य कृष्णानामधेयस्य बालजी वेंकटनामधेयस्य सहकुटुंबानां అందరూ ఒకసారి గోత్రం పేరు చెప్పుకోండి. నిత్య పూజా కార్యక్రమం ఉన్న వాళ్ళందరూ కూడా ఈ యొక్క పూజా కార్యక్రమంలో పాల్గొనవచ్చు. ఎవరైతే నెల 300 పెడుతున్నారో వాళ్ళు నిత్య పూజ మెంబర్స్ వాళ్ళు సాయంకాలం 6 లోపల వస్తే మీరు కూడా స్వయంగా ఈ పూజా కార్యక్రమం చేయవచ్చు. దీనికి ఎటువంటి టికెట్ లేదు, కానీ మీరు నిత్య పూజ మెంబర్ అయి ఉండాలంటే. కాబట్టి అందరూ అవకాశాన్ని వాడుకోండి. కార్తీక మాసానికి 2 రూపాయలు పెట్టే వాళ్ళకి కూడా అవకాశం ఉంది. ఈ నెలలో ఒకరోజు మాత్రం కూర్చొని చేసిన అవకాశం ఉంటుంది. పూర్వసంకల్ప ప్రకారం సౌరశాన గోత్ర మనోచారిణం దేశ సుజాతనం దేశ కృష్ణానం దేశ బాల్య వెంకటనామ దేశ సహకుటుంబానం అందరూ మీ గోత్రం అని చెప్పుకున్నారా? మమ అనుకోండి. సహకుటుంబానం క్షేమ స్థైర్య విజయ అభయ ఆయు ఆరోగ్యత సిద్ధ్యర్థం ధర్మ అర్థ కామ మోక్ష చతుర్విధ పురుషార్థ ఫల సిద్ధ్యర్థం ప్రత్యేకం కార్తీక దామోదర స్వామి సహిత భవానీ శంకర సంపూర్ణ అనుగ్రహ కటాక్ష సిద్ధ్యర్థం కార్తీక మాసే ఆకాశదీప దేవత ఆరాధనం కరిష్యే. దీపాలను వెలిగించాక వాళ్ళ ఆంజనేయ స్వామికి తమలపాకులతో పూజ ఉంటుంది. అవకాశం ఉన్న వాళ్ళు వచ్చి అందులో కూడా పార్టిసిపేట్ చేసి ఇంటికి వెళ్ళండి. దీపాలు వెలిగించిన తర్వాత ఆ పూజ ఉంటుంది. ఓం ధ్రువంతే రాజా వరుణో ధ్రువం దేవో బృహస్పతి ధ్రువంత ఇంద్రస్యాగ్నిశ్చ రాష్ట్రం ధారయతాన్ ధ్రువం. ఓం బుద్ధేభ్యః జాతవేదో అపర్ణం జన్మనాన్ యతోగతమయమావహ జీవనం చ విదోదితః రాజ్యం ధ్రువస్య సంయుక్తం బహునా యోజితం మయ గృహాణ మంగళం దేవం త్రైలోక్య దిమిరాపహం పద్యా దీపం ప్రయచ్చామి దేవాయ పరమాత్మనే. దీపాన్ని కొంచెం బొట్టు పెట్టండమ్మా. దీపదేవతాభ్యో నమః. అలంకరణార్థం హరిద్రాచర్మతి కుంకుమాన్ని సమర్పయామి. దీపస్థలే అక్షతాన్ని నిక్షిప్య నమస్కారం అక్షతలే నమస్కారం చేసుకోండి. నమస్కారాన్ని సమర్పయామి. ఒక పుష్పం తీసి నమస్కారం చేసుకోండి. ధ్యానం
सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायण नमोस्तुते श्रीमात्रे नमः श्रीमात्रे नमः श्रीमात्रे नमः ध्यायामि दीपदेवताभ्यो आकाशदीपदेवताभ्यो नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि नवरत्नगजसिंहासनासमिते पुष्पं समर्पयामि आवाय देवता वस्त्रयुग्मार्थं वस्त्रयुग्मम् एवं वस्त्राणि वसावसा दहिवारसिद्धामन्तवसर्गाः अवाजरतमृतानि विस्वर्त्यानि रावरणासचेदे वस्त्रयुग्मं समर्पयामि गन्धं पूजयन्ति गन्धद्वारान्तरादर्शान् जपष्टाङ्गरेशने ईश्वरेकं सर्वभूतानां दामिहोपये श्रियं दिव्यश्रीचन्दनं समर्पयामि हरिद्राचूर्ण संयुक्तं कुङ्कुमं कामदायकं गृहाण परमानन्द परमेश्वरि नमोस्तुते हरिद्राचूर्ण कुङ्कुमान् समर्पयामि हिमासमुश्रेष्ठाय पुष्पाधिवासिता भूता ब्रह्मपवित्रेण पुता सूर्यसलहसमये पुष्पं समर्पयामि हेमन्तिकामूलचम्पकभाटराज पुन्नागजाति करवीरसापुष्पे बिल्वप्रवाल तुलसीधरमल्लिकाभित्वां पूजयामि श्रीमात्रे नमः ॐ लक्ष्मीं श्रीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेवतां लोकैकधीमाङ्कुरां श्रीमन्मन्दकटाक्षलब्धैपवित्रब्रह्मेन्द्रगङ्गाधरां स्वां त्रैलोक्यकुटुम्बनीं दर्शयां वन्दे मुकुन्दप्रियां शुद्धलक्ष्मीं मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीलक्ष्मीं वरलक्ष्मी च प्रसन्नां सर्वदा वराङ्कदौर्भासमवेदिमुद्रां घरेर्वान्तिङ्गमलासनस्तां बालार्ककोटिप्रतिमामणेत्रां भजेहं जगदीश्वरीतां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायण नमोस्तुते श्रीमात्रे नमः नानाविधपरिमलपुष्पपूजार्चनं कुङ्कुमार्चनं समर्पयामि धूपं वनस्पतिर्भेदविजयनाना गन्धस्वापितः अग्रेय सर्वदेवानां धूपोऽयं प्रदीयतां यत्पुरुषं यदहो गजिराविकल्पयन् नो गङ्गमस्तको बाहो का भूरूपाठावच्येते ॐ परमान्त्रयातनदां प्रधाननम्यानन्दमन्दस्वन्य वैदेवद्विजा विष्णोदेवत्वं परमस्वित्य धूपमाधापयामि आवायदेवताः प्रत्यक्षदीपं दर्शयामि धूपदीपान्तसुध आचमनीयं समर्पयामि नैवेद्यम् नैवेद्यं भौर्वस्वात् अस्तमित्रवरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् सत्यन्तवतेन परिषञ्चामि अमृतमसमृताधुर्जस्कमर्गं सोमाशं महावाय देवताकार्देव देवताभागं नारिकेल नैवेद्यं पिञ्जन्मोप्रणा स्वाहा अपाना स्वाहा अव्याना स्वाहा अवधाना स्वाहा समाना स्वाहा मध्ये मध्ये पानीयं समर्पयामि अमृतपत्राभं हस्तपुरुषालयं पादपुरुषालयं पुनः आचमनेयं समर्पयामि विचक्रमे ताम्बूलादं अक्षतान् समर्पयामि अनन्तरे मङ्गलनीराजनम् मङ्गलनीराजनम् ओम वेदाहमेतनीराजनम् ओम वेदाहमेतं पुरुषं महन्तं माधेज्यवर्णं तमस्तवारे सर्वाणि रूपाणि विजस्य धीरः नामानि धृत्वास्पतिहास्ते घोरे घोरे घोरघोरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्त्रधूपेभ्यः आनन्दकर्पूरमङ्गलनीराजनं शुद्ध आचमनेयं समर्पयामि आकाशदेवदेवताभ्यो नमः नीराजनं समर्पयामि नमः पार्वतीपतये हर हर महादेव हर लक्ष्मी वेंकटरमण गोविंद बोलो बोहिनपल्ली पोचम्म माता की पुष्पं तीसुकोंडि मंत्रपुष्पं सर्वमंगलमांगल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यंबके देवी नारायण नमोस्तुते श्रीमात्रे नमः वेदोक्त सुवर्ण दिव्य मंत्रपुष्पं समर्पयामि प्रदक्षिण नमस्कारं यानि పొద్దున అక్షరం తీసుకో ఎందుకు తీసుకోవాలో ఇందులో చెప్పాను నేను
यानि कानि पापानि जन्मान्तरकृतानि च तानि तानि नश्यन्ति प्रदक्षिणं पदे पदे पापोऽहं मम कर्माणं पापात्म भवतुं भव राहिमान्तर्यादेव शरणागतस्थल यथा शरणन्नासि त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष परमेश्वरे आत्मप्रदक्षिणनमस्कारान् समर्पयामि साष्टाङ्गनमस्कारान् समर्पयामि अपराधनमस्कारान् समर्पयामि अक्षंतम తీసుకోండమ్మా చెప్పండి మంత్రహీనం క్రియాహీనం భక్తిహీనం పరమేశ్వరి యత్పూజితం మయా దేవి పరిపూర్ణం తదస్తు మే అలా వేసేయండి అనయాజన ఆవాహన షోడశోపచార పూజ భగవాన్ భగవతి సర్వాత్మై ఆకాశదీపదేవత సుప్రియత సుప్రసన్నవరద భవంతు ఏతత్వరం సర్వం శ్రీ ఆకాశదీపదేవత పాదుకార్పితమస్తు తథాస్తు नमः पार्वतीपतये हर हर महादेव हर शंभो शंकर अंडी रेडी गाరు రండి ఇందులో అందరూ కూర్చొని చేసుకోవచ్చు నిత్య పూజలు ఉండొచ్చు కార్తీక మాసం పూజ చట్టం అందరూ చేయవచ్చు కాకపోతే 6 గంటల రావాలి ముందు పేరు రాయించుకోవాలి ఆయన రాస్తాడు పేరు రాయించుకోండి కాకపోతే టైంకి రావాలి మీరు ఎప్పుడైతే ప్రాక్టీస్ అవుతుంది అని చెప్పండి అంటే మీతో పాటు ఇద్దరు నిన్న ముగ్గురు కూర్చున్నారు అలాగే జై జై శంకర హర హర శంకర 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 నమః పార్వతీపతయే హర హర మహాదేవ హర ఓ శంకర ఈ దీపాలు వెలిగించండి ఈ 2 సామాన్లు పెట్టండి